લોકાભિરામ રણરંગતરમ રાજીવનેત્રં રઘુવંશનાથં કારુણ્યરૂપ કરુણા શ્રીરામચંદ્રં શરણ પ્રપદે જય શ્રી કૃષ્ણ મિત્રો ઉત્સવનું મહિમા ચેનલમાં આપનું સ્વાગત છે શ્રીરામ અષ્ટોતર સતનામાવલી શ્રીરામના એકસો આઠ નામ ઓમ શ્રીરામાય નમ ઓમ રામભદ્રાય નમચંદ્રાય ન ओ शाश्वताय नम ओं राजीवलोचनाय नम ओम श्रीमते नम ओम राजेन्द्राय नम ओम रघुपुगवाय नम ओम जानकीवल्लभाय नम ओम चैत्राय नम ओम जीतमित्राय नम ओम जनार्दनाय नम ओम विश्वामित्रप्रियाय नम ॐ दान्ताय नमः ॐ शरण्यत्राणतत्पराय नमः ॐ वालीप्रमथनाय नमः ॐ वाग्मिने नमः ॐ सत्यवाचे नमः ॐ सत्यविक्रमाय नमः ॐ सत्यव्रताय नमः ॐ व्रतधराय नमः ॐ सदाहनुमदाश्रिताय नमः ॐ कौशलेयाय नमः ॐ खरध्वंसिने नमः ॐ विराधवधपण्डिताय नमः ॐ विभीषणपरित्राणाय नमः ॐ हर्कोदण्डखण्डनाय नमः ॐ सप्तताडप्रभेत्रे नमः ॐ दशग्रीवशिरोहराय नमः ॐ जागदग्न्यमहादर्पदडनाय नमः ॐ ताटकान्तकाय नमः ॐ वेदात्मने नमः ॐ भवरोगैकस्य भेषजाय नमः ॐ दूषणत्रिशिरोहन्त्रे नमः ॐ त्रिमूर्तये नमः ॐ त्रिगुणात्मकाय नमः ॐ त्रिविक्रमाय नमः ॐ त्रिलोकात्मने नमः ॐ पुण्यचारित्रकीर्तनाय नमः ॐ त्रिलोकरक्षकाय नमः ॐ धन्विने नमः ॐ दण्डकारण्यकर्तनाय नमः ॐ अहल्याशापशमनाय नमः ॐ पितृभक्ताय नमः ॐ वरप्रदाय नमः ॐ जितेन्द्रियाय नमः ॐ जीतक्रोधाय नमः ॐ जीतमित्राय नमः ॐ यक्षवानरसन्धातिने नमः ॐ चित्रकूटसमाश्रयाय नमः ॐ जयन्तत्राणवरदाय नमः ॐ सुमित्रापुत्रसेविनाय नमः ॐ सर्वदेवाधिदेवाय नमः ॐ मृतवानरजीवनाय नमः ॐ मायामारीचहन्त्रे नमः ॐ महादेवाय नमः ॐ महाभुजाय नमः ॐ सर्वदेवस्तुताय नमः ॐ सौम्याय नमः ॐ ब्रह्मण्याय नमः ॐ मुनिस्तन्तुताय नमः ॐ महायोगिने नमः ॐ महोदराय नमः ॐ सुग्रीवेप्सितराज्याय नमः ॐ सर्वपुण्याधिकफलाय नमः ॐ स्मृतसर्वाधनाशनाय नमः ॐ आदिपुरुषाय नमः ॐ परमपुरुषाय नमः ॐ महापुरुषाय नमः ॐ पुण्योदयाय नमः ॐ दयासाराय नमः ॐ पुराणपुरुषोत्तमाय नमः ॐ स्मितवक्त्राय नमः ॐ मितभाषिणे नमः ॐ पूर्वभाषिणे नमः ॐ राघवाय नमः ॐ अनन्तगुणगम्भीराय नमः ॐ धीरोदात्तगुणोत्तराय नमः ॐ मायामानुषचारित्राय नमः ॐ महादेवादिपूजिताय नमः ॐ सेतुकृते नमः ॐ जीतवाराशये नमः ॐ सर्वतीर्थमयाय नमः ॐ हरये नमः ॐ श्यामाङ्गाय नमः ॐ सुन्दराय नमः ॐ शुराय नमः ॐ पितवासाय नमः ॐ धनुर्धराय नमः ॐ सर्वयज्ञाधियाय नमः ॐ यज्ञाय नमः ॐ जरामरणवर्जिताय नमः ॐ विभीषणप्रतिष्ठात्रे नमः ॐ सर्वापगुणवर्जिताय नमः ॐ परमात्मने नमः ॐ परस्मै ब्रह्मणे नमः ॐ सच्चिदानन्दविग्रहाय नमः ॐ परस्मै ज्योतिषे नमः ॐ परस्मै धाम्ने नमः ॐ पराकाशाय नमः ॐ परात् परात्परस्मै नमः ॐ परिसाय नमः ॐ पारगाय नमः ॐ पाराय नमः ॐ सर्वदेवात्मकाय नमः ॐ परस्मै नमः ॐ वेदान्तसाराय नमः ઓ રવે જગદ્રુરવે નમ રામા અષ્ટોતર સંપૂર્ણ બોલો રામચંદ્ર ભગવાન કી જય